ॐ जनानां त्वा गणपतिगुहवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन् सीदसादनं प्रणो देवी सरस्वती वाजे भर्वाजिनीवदिनामवित्रवधू गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः सह न भवतु सह नौ भुनक्तु सः वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्युषावहै ॐ शान्ति शान्ति शान्तिः ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्दये अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेत्पुण्डरीकाक्षं स बाह्याभ्यन्तर रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाय ना सेताय पदये नमः गोपालरत्नं भुवनैकरत्नं गोपाङ्गनायौवभाग्यरत्नं श्रीकृष्णरत्नं सुरसेव्यरत्नं वन्दामहे यादव वंशरत्नं कृपासमुद्रं सुमुखं त्रिनेत्रं जडाधरं पार्वति वामभागं सदाशिवं रुद्रमनन्तरूपं चिदंबरेश हृदि भावयामि चप्तब्रह्ममयि चराचरमयि ज्योतिर्मयि वाङ्मयि नित्यानन्दमयि निरञ्जनमयि तत्वन्मयि चिन्मयि तत्त्वातीतमयि परात्परमयि मायामयि श्रीमयि सर्वैश्वर्यमयि सदाशिवमयि मां पाहि मूकाम्बिके नमस्ते विघ्नरूपाय नमस्ते विघ्नहारिणे नमस्ते सर्वरूपाय सर्वसाक्षिन्नमोऽस्तु ते षडाननं कुङ्कुमरक्तवर्णं महावीं दिव्यमयूरवाहनं रुद्रस्य सूर्यं सुरसैन्यनाथं भुहं सदा शरणमहं प्रपद्ये आश्यामकोमलविशालधनुचित्रवासोत्पलमामहस्त उत्तुङ्गरत्नमगुडं कुडिलाग्रगेशं शास्तारमिष्टवरदं शरणं प्रपद्ये अञ्जनानन्दनं वीरं जानकीशोगनाशनं कबीशमक्षहन्धारम् वन्दे लङ्गाभयङ्करम् आनन्द आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधयुक्तं योगीन्द्रमीठ्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं नमामि आनन्दलीलामयविग्रहाय हेमाभ दिव्यच्छविसुन्दराय तस्मै नमो नमस्ते कृष्णकृष्णेदि भाषन्तं सुस्वरं सुमनोहरं यदि वेषधरं सौम्यं श्रीचैतन्यं नमाम्यहम् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरुसाक्षात्परद्ब्रह्म तस्मै श्रीगुरवे नमः सिन्दूरारुणविग्रहां त्रिनयनं माणिक्यमौलिस्फुरतारानायकशेखरां स्वितमुखी माक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नखडस्थरक्तचरणां ध्यायेत्परामम्बिगाम् ॐ श्रीलिताम्बिकायै नमः ॐ अस्य श्रीमद्भगवद्गीतामालामन्त्रस्य भगवान् वेदव्यासऋषिः अनुष्टुप्छन्दः श्रीकृष्णः परमात्मा देवता अशोच्यानन्यशोचस्त्वं प्रज्ञा वादांश्च इति बीजं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्तिः अहं त्वा सर्वभावेभ्यो मोक्षयिष्यामि मा शुजः इति श्रीकृष्णप्रीत्यर्थे पाठे विनियोगः ध्यानम् ॐ पाराशल्यवजः सरोजममलं गीतार्थगन्धोत्कडं नानाख्यानगकेसरं हरिगदा सम्बोधनाबोधितं लोगे सज्जनषट्पदैरहरः मुदा भूयात्पारदपङ्कजं कलिमलप्रध्वंसि न श्रेयसे ॐ पार्थाय प्रतिबोधिता भगवदा नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतां बदवर्षिणीं अम्ब त्वामनुसन्धामि भगवद्गीते भवद्वेषिणी ॐ नमोऽस्तु देव्यास विशालबुद्धे फुल्लारविन्दाय दपत्रनेत्रा येन त्वया भारत प्रज्वालितो ज्ञानमयः प्रदीपः ॐ ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः ॐ सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वुग्धं गीतामृतं महद वसुदेव सुदं देवं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् ॐ भीष्मद्रोणतडा जयद्रथ जला गान्धारनीलोपला शल्यग्राहवति कृपेण वहिनी कर्णेन वेलाकुला अश्वत्थामा विकर्णघोरमगर दुर्योधनावर्तिनी सोत्तीर्णाखलु पाण्डवैरणनदी कैवर्त केशवा ॐ मूकं करोति वाचालं पङ्गुं लङ्घयदे गिरिम् यत्कृपातमहं वन्दे परमानन्दमाधवम् ॐ यं ब्रह्मा वरुणेन्द्र रुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितदत्यते न मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्दं वडस्य पत्रस्य पुडेशयानं बालं मुकुन्दं मनसा स्मरामि हरि ॐ तत्सद श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः ॐ श्रीकृष्णाय परस्मै ब्रह्मणे नमः ॐ नमो वासुदेवाय श्रीमद्भगवद्गीता भगव अथद्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाजा तं तथा कृपयाविष्टम् अश्रुपूर्णागुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदना श्रीभगवानुवाच कुत स्वाकशमिदं विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्ग्यम् अकीर्तिकरमर्जुना क्लैब्यम् आस्मा पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठः परं तप अर्जुनौ वाच कथं भीष्ममहं संघे द्रोणं च मधुसूदना इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदना गुरुन् अहत्वा हि महानुभावान् श्रेयोमपीहलोके हत्वांसु गुरूनि हैव भुञ्जीय भोगान् रुधिरप्रदिग्धा न चैतत् गिरीयो यत्त्वा जये मय दिवानो जयेयु याने हत्वा न जिजीविषामः ते वस्तिधा प्रमुखे धातराष्ट्राः कार्पण्यदोषो अपहृदस्वभावः पृच्छामि त्वा धर्मसमूढचेतः यत् श्रेयस्यान्निश्चितं ब्रूहितन्मे शिष्यस्तेऽहं सातिमाप्त्वा प्रपन्नं न हि प्रपश्यामि यत् शोकमुच्छोषणमिन्द्रियाणाम् अवाप्यभूमौ असपद्मृद्धं राज्यं सुराणामपि चाधिपत्यं संजय उवाच एवमुक्त्वा हृषीकेशं गुडा केशः परं तप नयोत्स इति गोविन्दम् उक्तात् उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशःप्रहसन्निवभारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च पार्षसे गदासून् अगदांशुंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्धरप्राप्ति धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्देया शीतोष्णः सुख आगमापायिनो नित्यां तां तिदिक्ष्वस्व भारता यं हि न पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सोमृतत्वाय कल्पदे ना सदो विद्यते भावो नाभावो विद्यते सदः उभयोरपि दृष्ट्वानयोस्तस्त्वदर्शिभिः अविनाशितु तत्विद्धि येन सर्वमिदं तदं विनाशमव्यसास्य न कश्चित् कर्तुमर्हति मे देहा नित्या स्योक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्मात्तु भारदा ययेन वेत्ति हन्दारं यश्चैनं मन्यते हदम् उभौ तौ न विजानीतो नायं हन्त्य न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनमजमव्ययं कथं सः पुरुषः पार्था कं खादयति हन्तिकं वासंसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि सम्यादि नवानि देही नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकाः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यस्सर्वगतस्ताणुर् अचलोऽयं सनातनः अव्यक्तोऽयमजुन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यं वा मन्यसे मृतं तथापि महाबाहो नैवं शोचितुमर्हसि जातस्य ध्रुवो मृत्युर्ध्रुवं जन्ममृतस्य च तस्माद् अपरिहार्यर्थ तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि अव्यक्तादा अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारदा अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवत् चैनम् अन्यशृणोति श्रुत्वाप्येनं वेदना चैव कश्चित् देही नित्यमवध्योऽयं देहे सर्वस्य भारता तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्बितुमर्हसि धर्म्यात् हि युक्ताश्रेयो अन्यत् क्षत्रियस्य न विद्यते यदृच्छया च उपपन्नं स्वर्गद्वारमपावृतं सुखिनक्षत्रिया पार्था लभन्ते युद्धमीदृशम् अथ चेत् धर्म्यं संग्रामं न करिष्यसि तदस्वधर्मं स्वधर्मं कीर्तिं चहित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य च कीर्तिर्मरणात् अतिरिच्यते हयातृणादुपरदं मंस्यन्ते त्वा महारथाः येषां ज त्वं मधुमदा भूत्वा यास्यसि लाघवम् च बहून् वदश्यन्ति तवाहिताः निन्दन्दस्तव सामर्थ्यं ततो दुःखधरं नु किं हदो वा प्राप्स्यसि वा स्वर्गं जित्वा वा भोक्ष्यसे मही तस्माद् उत्तिष्ठकौन्देया युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जया जयौ तदो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा तेऽभिहिता सङ्घे यो बुद्धिर्योगेत्युमां शृणु बुद्ध्या युक्तो यया पार्था कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायदे महतो भयात् व्यवसायात्मिका बुद्धिर् एके बहुश्यागाह्यनन्दाश्च बुद्धयो व्यवसायिनां यामिमा पुष्पितां वाचं भवन्ति विभश्चिदाः वेदवादरदाः पार्था नाद्यदिस्तीतिवादिनः कामात्माना स्वर्गपराजन्मकर् जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानाम् तयापहृदचेदसां व्यावसायिकात्मा व्यावसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्या विषयादेव निस्त्रैगुण्यो भवार्जुन निर्द्वन्दो नित्यसत्त्वस्तो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वदः संबलुदोदगे तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानदः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहे दुर्भूर्मा ते सङ्गोस्त्व कर्मणि योगस्तः कुरु कर्माणि सङ्गं त्यक्त्वा धनं जया सिद्धसिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण्य ह्यवरं कर्म बुद्धियोग धनं जया बुद्धौ शरणमन्यश्च कृपणाः फलहेतवः भुक्तियुक्तो जहातीह उभे सुकृतदुष्कृते तस्मात् योगाय युजस्व योगः कर्मसु कौशलं कर्मजं भुक्तियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविमुक् विनिर्मुक्ताः पदं गच्छन्त्यनामयम् जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयं यदा ते मोहकलिलं बुद्धिर्व्यधितरिष्यति तदा गन्धासि निर्वेदं श्रोतव्यस्य सुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधौ अचला समाधावचलो बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाजा स्थितप्रत्यस्य का भाषा समाधिस्तस्य केशवा स्थितधीः किं प्रभाषेद किमासीद व्रजेत किं प्रजहादि यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्ट स्थितप्रज्ञस्तदोच्यते दुःखेष्व सुखेषु विगतस्पृहा वीतरागभयक्रोधा स्थितधिर्मुनिरुच्यते यः नभिस्नेहस्तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रदिष्टिता यदा संहरदे चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्य तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यदा द्योह्यपि कौदेय पुरुषस्य विपश्चिदः इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीद मत्परः वशे हीयस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसा सङ्गस्तेषूपजायते सङ्गात् सञ्जायदे कामः कामात् क्रोधोऽपि जायते क्रोधात् भवति सम्मोहा सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति त्यागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधे आत्मा प्रसादमधिगच्छति दि, प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसौख्याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न ना चायुक्तस्य भावना न च भावयदशन्ति अशान्त्यस्य उत सुखम् इन्द्रियाणां हि चरदां यन्मनोऽनुविधीयते तदस्य हरधिप्रज्ञां वायुर्नावमिवाम्भसि तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यान् यानिषा सर्वभूतानां तस्यां जागर्ति जागर्तिसंयमी यस्यां जागृतिभूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमजलप्रदिष्टं समुद्रमाब प्रविशन्ति यद्वत् तद्वत् प्रविशन्ति सर्वे स शान्तिमवाप्नोति न कामकामी विहाय कामान् य सर्वान् पुमां शरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमति एषा ब्राह्मी स्थितिः पार्थ नैना प्राप्य विमुह्यति स्थित्वा स्यामन्दकालेऽपि ब्रह्मनिर्वाणमृच्छति इति ओ हरि ओं तत्सद इति श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः गीता माहात्म्यम् गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयदः पुमान् विष्णोः पदमवाप्नोति भयः शोकादिवर्जितः गीताध्ययनशीलस्य प्राणायाम परस्य च नैव सन्धिः पापानि पूर्वजन् पूर्वजन्म च मलनिर्मोचनं पुंसां जलस्नानं दिने दिने वसि स्नानम् संसारमलनाशनं गीता सुगीता कर्तव्या किमन्यः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुहपद्माद् विनिसृताः भरदा भारदामृतसर्वस्वं विष्णोर्वक्त्रात् विनिसृतं गीता गङ्गोदगं पीत्वा विद्यते एकं शास्त्रं देवकीपुत्रगीतं एको देवो देवकीपुत्र एव एको मन्द्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा सर्ववेदमयी गीता सर्वधर्ममयो मनुः सर्वतीर्थमयी गङ्गा सर्वदेवमयो हरिः हरि ओं तत्सद जय भगवद्गीते ॐ जय भगवद्गीते हरिः कमलविहारिणि सुन्दरसुपुनीते ॐ जय भगवद्गीते कर्मसुमर्मप्रकाशिनि कामासक्तिहरा तत्त्वज्ञानविकासिनि विद्याब्रह्मपरा ॐ जय भगवद्गीते रहस्य निर्मलमलहारी शरणरहस्यप्रदायिनी सुखकारी ॐ जय भगवद्गीते प्रागद्वेषविदारिणि कारिणि मोदसदा भवभयहारिणि परमानन्दप्रदा ॐ जय भगवद्गीदे आसुरभावविनाशिनी नाशिनि तमरजनी दैवी सद्गुणदायिनी हरिरसिगासजनी ॐ जय भगवगीते समदात्यागशिखावनि हरिमुखकी वाणि सकलशास्त्र की स्वामिनी श्रुति की कीराणि ॐ जय भगवद्गीते सुधा बरसावनी ಮಾತೃ ಕೃಪಾ ಕೀ ಜಯ ಹರಿಪದ ಪ್ರೇಮದಾನಕನೋ ಕಲಿಜೇ ಅಪನೋ ಕಲಿಜೇ ಜಯ ಭಗವದ್ಗೀತೆ ಓಂ ಜಯ ಭಗವದ್ಗೀತೆ ಹರಿ ಹಿಯ ಕಮಲ ವಿಹಾರಿಣಿ ಸುಂದರ ಸುಪುನೀತೆ य भगवद्गीते ॐ जय भगवद्गीते ॐ श्रीगीता मायिकी जय ॐ ब्रह्मानन्दं परमसुगतं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतम् भावादीतं त्रिगुणरहितं सद्गुरुं तं नमामि स्वस्तिप्रजाभ्यः परिपालयन्तां न्यायेण <्न्याएना> मार्गेण महीमहिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः कायेन वाचा मनसेन्द्रियर्वा बुद्ध्यात्मना वा प्रकृते स्वभा करोमि यद्यत् सकलम्बरस्मै नारायणाय यदि समर्पयामि सदाशिवाय यदि समर्पयामि जगदम्बिका समर्पयामि ॐ पूर्णमदः पूर्णमिदं पुर्ना पूर्णात् पूर्णमुदच्यते पुर्ना पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यदे ॐ शान्तिः ॐ त्र्यम्बकं त्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृताद ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् बन्धनान् उर्वारुगमिवबन्धनान् मृत्योर्मुक्षीयमामृताद ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् सुगन्धिम्बुष्टिवर्धनम् उर्वारुगमिवबन्धनान् मृत्योर्मुक्षीयमामृदाद ॐ शान्ति शान्ति शान्तिः श्री की जय नमः हर हर महादेवा जनकीजीवनस्मरणं जय जय राम राम ॐ शांति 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 गुरुकडाक्षं सम्पूर्णम्